नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दशकम्पत् आर् परशुरामचरितम् अत्रेहे पुत्रतया पुरात्वमनसूयाम् हि दत्ताभिदो जादः शिष्यनिबद्धतद्धिदमनाः स्वस्तच्चरन् कान्दया दृष्टो बत्ततमेन हे हयमही पालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय ददिदस्वै नैव सत्यम् कर्तुमदार्जुनस्य च वरम् तच्छक्थिमात्रानदम् ब्रह्म द्वेषि तदाखिलम् नृपकुलम् हन्तुम् च भूमेर्बरम् जमदग्निदो भृगुकुले त्वम् देणुकायाम् हरे रामो नाम तदात्मजेष्वरजः सम्मदम् लब्धान्नायगण दशवयाः गन्धर्वराजे मराक् आसक्ताम् किल मादरम् प्रदिपिदुः क्रोधाकुलस्याज्ञया तादाज्ञादिगसोदरैः सममिमाम् चित्वा दशान्दात् तेषां जीवनयोगमापिदवरम् माता च देदाध्वरान् पित्रा मातृमुते स्तवाहृद वि यद्धेनोर्निजादाश्रमाद् आराध्य गौरीपदिम् लब्ध्वा तत्परशु तदुक्तदनुजच्छेदि महाशादिहम् प्राप्तो मित्रमदाकृदौ व्रणमुनिम् प्राप्यागमः स्वाश्रमम् आगेडोपगदोऽर्जुनः सुरगवी सम्प्राप्त सम्बद्गणैः त्वत्पित्रा परिपूजितः पुरगदो दुर्मन्त्रिवाचा पुनः गाम् क्रेतुम् सचिवम् न्ययुक्त कुदिया तेनाभिरुन्धन् मुनिप्राणक्षेब सरोषगोकतचमूचक्रेण वल्सो हृदः शुक्रो जीविदतादवाक्यचलिद क्रोधोदसख्या समम् बिभ्रध्यादमहोदरोपहनिहितम् कुडारं चाबं कुडारं शरान् आरूढः सह वाहयन्द्र माहिष्मदी माहिष्मदीमाविशन् वाग्विर् वल्समदा सुषिचिदिपदौ सम्भ्रास्तु सङ्गरम् पुत्राणामयुतेन सेनानिभि अचौहिणीभिर्मः सेनानिभिः अनेकमित्रनिवहैः व्यासृम्पिता योदनः सद्यस्त्वक्कुडारबाणविदळन् निःशेषसैन्योकरो बीदिभ्रकृद नष्टशिष्टतनयः मापदद् एहयः लीलावारिद नर्मदा जलवलल्लंगेश गरुवापः श्रीमद्बाहु सहस्रमुक्तबहुश्रास्त्रम् निरुन्दन्नमुम् चक्रे तुय्यद वैष्णवेऽपि विपले हरिं त्वा मुदा चिद चिदसर्वदोषमवधीः सोगात् परम् ते पदम् भूयोमशिदकेहयात्मजगणैः ता देहदे वेणुकाम् आज्ञानां हृदयम् निरीक्ष्य बहुशो घोराम् वहन् ्यानानीदरदायुधस्तमकृदाः विप्रद्रुहक्षत्रियान् दिक्चक्रेशुकुडारयन् कुडारयन् विशिगयन् निःक्षत्रियाम् मेदिनी तादो जीवनकृन्दृपालकुलम् त्रिःसप्तकृत्वो जयन् सन्दर्भ्यादसमन्दपञ्जगमहारक्तौ हृदौहे पितृन् यज्ञेष्माम् अपि काश्यपादिषु दिशल् साल्वेन युध्यन् पुनः कृष्णो मुम् निष्यति दिशमिदो कुमारैर्भवान् यस्याणि महेन्द्रभूभृदि तपस्तन्वन् पुनर्मज्झिताम् गोकर्णावधिसागरेण धरणीम् दृष्ट्वा तितस्तापसैः द्यातेषा सकृतानला स्रचकितम् सिन्धुम् उल्सार्यो द्रुत केरलो भृगुपदे वादेश संरक्षमा नारायणा अखिल गुरो भगवन् नमस्ते हरे कृष्णा कुर्वायुरप्पा नारायण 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 गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द